यूक्रेन संकटम् आलक्ष्य प्रधानमन्त्रिणः मोदिनः वैश्विकनेतृभिः साकं चर्चाक्रमः। प्रधानमन्त्री मोदी यूरोपीय परिषदः अध्यक्षेण चार्ल्स माइकल इत्यनेन साकं दूरभाषमाध्यमेन समभाषत। फ्रांस पोलैंड राष्ट्रपतिभ्यामपि चर्चा। प्रधानमंत्री मोदी गंगा इत्यभियानान्तर्गतम् अनवरतं समीक्षां कुरुते। प्रवर्धमान वर्तमान स्थितिं समीक्षितुम् उच्चस्तरीयोपवेशनम्। अभियाने सम्मिलितं वायुसैन्यबलस्य C-17 ग्लोबमास्टर इत्येतत् मालवाहक विमानम्। यूक्रेनदेशे युद्धग्रस्त क्षेत्रेभ्यः अद्य विमानत्रयेण भारतीयाः स्वदेशं प्रत्यागमिष्यन्ते। केंद्रीय नागरिकोड्डयन मंत्री ज्योतिरादित्य सिंधियाः बुखारेस्ट इत्यत्र भारतीय राजदूतेन सह निष्क्रमणाभियाने चर्चाम् अकरोत्। अपरतः पोलैंड राजधान्यां स्थिते भारतीय दूतावासेन भारतीयेभ्यः परामर्शः प्रख्यापितः। यूक्रेन रूसयोर्मध्ये संकटम् अतोपि गहनायते। राजधान्यां कीव नगरे मुख्य टीवी टावर इत्याख्ये भवने विहितेन आक्रमणे 5 जनाः मृत्युम् उपगताः। आक्रमणकारणेन यूक्रेन नैकासु वार्तावाहिनीषु प्रसारणम् अवरुद्धम्। राष्ट्रपतिना स्वीय समकक्षेण बाइडेन इत्यनेन समं दूरभाषमाध्यमेन समभाषितम्। प्रधानमंत्री नरेंद्र मोदी प्रौद्योगिकी सक्षम विकास इत्याख्यस्याः आभासीय संगोष्ठ्याः पूर्णसत्रं संबोधयिष्यति। भारतीयं प्रशासनम् ऐषमः 22-द्विसहस्रतमाब्दी के वित्त संकल्पना पत्र के घोषणानां कुशलतया कार्यान्वयने साहाय्यम् उपपादयितुं विभिन्न क्षेत्रेषु अंतर्जालीय माध्यमेन संगोष्ठ्यः आयोजयति। अपि च उत्तर प्रदेशे विधानसभा निर्वाचनान्यालक्ष्य सप्तमे अन्तिमे च चरणाय मतदानं जवीयस्य गत्या प्रवर्धते। प्रधानमंत्री मोदी अद्य सोनभद्र गाजीपुर इत्यत्र जनसभाः करिष्यति। अपरतः अमित शाहः जगत्प्रकाश नड्डाः कांग्रेस नेता प्रियंका गांधी प्रचारे संलग्नाः। राज्ये षष्ठमचरणात्मकं मतदानं श्वः समनुष्ठास्यते। अभिवादये, अयमहं संजय दत्त सतीः। अत्र भवतीनां च स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। यूक्रेन देशे विवर्धमानं संकटम् आलक्ष्य प्रधानमंत्री नरेंद्र मोदी वैश्विकनेतारः अनवरतं चर्चां कुरुते। प्रधानमंत्री मोदी यूरोपीय परिषदः अध्यक्षेण चार्ल्स माइकल इत्यनेन साकं दूरभाषमाध्यमेन समभाषत। प्रधानमंत्री मोदी यूक्रेन देशे प्रतिकूल परिस्थितिं तथा च तत्र समुपजातं मानवीय संकटं च आलक्ष्य महद्दुःखं प्राकाटयत्। असौ वार्ताक्रमं प्रवर्तयितुं भारतस्य याचना अपि पुनस्मारयत्। प्रधानमंत्री मोदी फ्रांस देशीयेन राष्ट्रपतिना इमैनुअल मैक्रों इत्यनेन सह अपि दूरभाषमाध्यमेन समभाषत। उभौ नेतारौ यूक्रेन देशे प्रवर्तमान स्थितिं निध्याय विचार विमर्शं कृतवन्तौ। मैक्रों मोदिनं चान्तरा प्रवर्तिते वार्ताक्रमे अस्मिन् यूक्रेन देशे प्रतिकूल स्थितिं तथा च तत्रत्य समुपजात मानवीय संकटं च निध्याय चिन्ता अभिव्यक्तीकृता। प्रधानमंत्री मोदी यूक्रेन युद्धस्य उभयोः पक्षयोर्मध्ये वार्ताक्रमस्य स्वागतं कृतवान्। प्रधानमंत्री मोदी पोलैंड देशस्य राष्ट्रपतिना आंद्रेज डूडा इत्यनेन साकमपि दूरभाषमाध्यमेन वार्ताम् अकरोत्। प्रधानमंत्री यूक्रेन देशात् भारतीय नागरिकान् निष्कासयितुं प्रवर्तिते अभियाने साहाय्याय पोलैंड प्रधानमन्त्रिणे धन्यवादं व्यज्ञापयत्। प्रधानमंत्री प्रवेशानुमतिं विनैव भारतीय नागरिकेभ्यः प्रवेशानुमतिप्रदानपूर्वकः पदक्षेपम् अपि प्रशंसितवान्। यूक्रेन देशे विवर्धमानं संकटम् आलक्ष्य प्रधानमन्त्रिणः मोदिनः आध्यक्षे विहिते उच्चस्तरीये समुपवेशने प्रवर्तमानस्थितेः समीक्षा समनुष्ठिता।
उपवेशने सुनिश्चितीकृतं यत् देशस्य सेवानिवृत्तसैनिकैः युद्धकाले सुरक्षानुष्ठानस्य परामर्शपराः दृश्यश्रव्याङ्कनसन्देशाः निर्मास्यन्ते। एते सन्देशाः वाहिनीषु सामाजिकसञ्चारतन्त्रांशेषु च प्रसारयिष्यन्ते। अनेन हि खारकीव इत्यत्र समुपजातयुद्धस्थितौ सङ्कटापन्नेभ्यः जनेभ्यः सुरक्षासम्बद्धपरामर्शाः प्राप्स्यन्ते। उपवेशने एतत् सबलम् उल्लिखितं यत् काठिन्यस्थितौ अपि भारतं कीवनगरतः स्वीयाः सर्वे नागरिकाः सुरक्षं विमोचिताः भारतेन इति। यूक्रेनदेशे तस्मिन् स्थितौ सङ्कटः अतोपि विवर्धितः यदा रूसदेशीयेन सैन्यबलेन यूक्रेनस्य द्वितीये सर्वतः बृहन्नगरे खार्कीवनगरस्य सेण्ट्रल् स्क्वायर इत्यत्र तथा च कीव इत्यस्य मुख्य टीवी टावर इत्याख्ये भवने विस्फोटः कृतः। यूक्रेनस्य अधिकारिभिः संसूचितं यत् एतस्मिन् आक्रमणे 5 जनाः हताः। तैः इदमपि उक्तं यत् एकः दूरदर्शननियन्त्रणकक्षः, एकं विद्युदापूर्तिकेन्द्रं च प्रभावितं जातम्। अनेन किञ्चित् कालपर्यन्तं वार्तानां प्रसारणम् अपि अवरुद्धम्। सममेव रूसस्य युद्धवाहनयुतस्य सैन्यबलस्य 65 किलोमीटर् मितं दीर्घसमूहम् अपि कीवनगरं प्रति गच्छन् दृष्टः। रूसस्य सैनिकाः दक्षिणे ओडेसा मारियुपोल इत्येते नगरे समेत्य देशस्य अन्यनगरेषु अपि सैन्यबलेन कार्यजातम् अनुष्ठीयते। एतेषु आक्रमणेषु 6 जनाः हताः। यूक्रेनदेशे प्रवर्तमानसङ्कटं निध्याय सहस्रशः जनाः सीमवर्तिषु पोलेण्ड, रोमानिया, हंगरी, माल्दोवा, स्लोवाकिया इत्येतेषु देशेषु शरणं याचन्ते। कारयानानां बसयानानां च सुदीर्घा पङ्क्तिः एतद्देशानां सीमवर्तिस्थात्रेषु स्थिता विद्यते। संयुक्तराष्ट्रम् अनुमन्स्यते यत् अनेन सङ्कटेन 40 लक्षसङ्ख्याकाः जनाः शरणागताः इति। शरणार्थिभ्यः संयुक्तराष्ट्रीय उच्चायुक्तः फिलिपो ग्रांडी इत्यसौ प्रावोचत् यत् 20,000-5 लक्षसङ्ख्याकाः जनाः यूक्रेनदेशं त्यक्तवन्तः। सर्वाधिकाः 80,000-2 लक्षसङ्ख्याकाः जनाः पोलेण्डदेशे शरणार्थिनः सञ्जाताः इति सूच्यते। साम्प्रतमपि रेलयानद्वारा शरणार्थिनः सीमवर्तिनगरे प्रिन्जेमिल् इत्यत्र प्राप्नुवन्ति। संयुक्तराष्ट्रे पोलेण्ड देशीयः राजदूतः क्रिजेस्तोफ् रजेस्जर्स्की इत्यसौ महासभां समसूचयत् यत् यूक्रेनदेशम् अतिरिच्य 25,100 देशीयाः नागरिकाः अपि पोलेण्डदेशं प्राप्नुवन्ति। जर्मनी देशीय गृहमन्त्रालयेन उक्तं यत् यूक्रेनदेशात् ह्यः 1800 संख्याकाः शरणार्थिनः जर्मनीं सम्प्राप्ताः। सीमवर्ती साइरेट्तः अपि रोमानियां सहस्राधिकाः शरणार्थिनः प्रवेशं कुर्वन्ति इति। यूक्रेनस्य राष्ट्रपतिः व्लोदोमिर् जेलेन्स्की इत्यसः उक्तवान् यत् देशस्य नगरेषु आवागमनं पूर्णरूपेण स्थगितं जातं, परं देशवासिनः स्वभूमेः रक्षायै स्वतन्त्रतायै च प्रयत्नशीलाः सन्ति। यूरोपस्य संसदि आभासीय संबोधने जेलेन्स्की वर्यः उक्तवान् यत् यूक्रेनवासिनः दृढरूपेण रूसस्य सेनां सम्मुखीकुर्वन्ति तथा च कोऽपि तेषाम् उत्साहभङ्गनं कर्तुं न शक्नोति। यूरोपीय संघेन एतत् सिद्धिं कुर्यात् यत् यूरोपीय संघः रूसदेशेन सह प्रवर्तमानयुद्धे यूक्रेनस्य पक्षे अस्ति। इतः प्राक् तेन यूरोपीय संघे सम्मिलितुम् आधिकारिक आग्रहपत्रे हस्ताक्षरं कृतम्। जेलेन्स्की वर्येण इदमपि कथितं यत् तेषां प्राथमिकता राजधान्याः कीव इत्येतस्याः सुरक्षा अस्ति। केन्द्रीय मंत्री जनरल वी.के. सिंहः पोलेण्ड देशस्य वारसा नगरे भारतीय छात्रैः सह मेलनं कृतवान्। ध्यातव्यम् अस्ति यत् एते 80,000 छात्राः श्री गुरु सिंह सभा इत्येतस्मिन् गुरुद्वारे निवसन्ति। यूक्रेनदेशात् भारतीय नागरिकान् पुनः स्वदेशम् आनेतुम् ऑपरेशन गंगा इत्येतत् अभियानं प्रवर्तमानम् अस्ति। एतस्मिन् एव क्रमे अभियानस्य समीक्षार्थं केन्द्रीय मन्त्री हरदीप सिंह पुरीः हंगरी देशस्य बुडापेस्ट नगरं सम्प्राप्तवान्।
अमेरिकायाः राष्ट्रपति जो बाइडेन इत्येषः अद्य भारतीय समयानुसारं प्रातः 7:30 श्वः प्रथमं स्टेट ऑफ द यूनियन इत्येतत् सम्बोधनं प्रदास्यति। स्वसम्बोधने जो बाइडेन इत्येषः रूसस्य उपरि प्रतिबन्धस्य घोषणाम् अपि कर्तुं शक्नोति इति अनुमीयते। भारतीयं प्रशासनम् ऐषमः 22,200तमाब्दीके वित्तसङ्कल्पनापत्रके घोषणानां कुशलतया कार्यान्वयने साहाय्यम् उपपादयितुं विभिन्नक्षेत्रेषु अन्तर्जालीयमाध्यमेन संगोष्ठ्यः आयोजयति। अस्मिन्नेव क्रमे प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रौद्योगिकी सक्षम विकास इत्येतन्नामकम् एकं वित्तसङ्कल्पनापरं संगोष्ठिपूर्णसत्रं सम्बोधयिष्यति। इयम् आभाषीय संगोष्ठी इलेक्ट्रॉनिक आसूचना विभागेन द्वारा समायोज्यते। अस्याः संगोष्ठ्याः द्वितीये भागे चतुर्णां विभिन्न विषयगतसत्राणाम् आयोजनं करिष्यते। एतेषु चतुर्षु विषयगतसत्रेषु प्रत्येकं सत्रस्य नेतृत्वं इलेक्ट्रॉनिक सूचना प्रौद्योगिक मंत्रालयः, दूरसंचार विभागः, वैज्ञानिकोद्यौगिक अनुसंधान विभागः, विज्ञान प्रौद्योगिक विभागः करोति। इयम् आभासीय संगोष्ठी श्रृंखला सर्वेषु क्षेत्रेषु कार्यान्वयन रणनीतिषु विचारार्थं सार्वजनिक निज क्षेत्राणि, शिक्षाविदः, उद्योग जगतः विशेषज्ञाः एकस्मिन् मञ्चे आनयति इति। उत्तर प्रदेश विधानसभा निर्वाचनानां षष्ठस्य चरणस्य मतदानस्य आयोजनं श्वः मार्च मासस्य 3 दिनाङ्के भविष्यति। एतस्मिन् चरणे 10 जनपदानां निर्वाचनक्षेत्रेषु मतदानं भविष्यति। एतेषु जनपदेषु अम्बेडकर नगर, बलरामपुर, सिद्धार्थनगर, बस्ती, गोरखपुर, महाराजगंज, कुशीनगर, देवरिया, संत कबीर नगर, बलिया सम्मिलितानि सन्ति। 67,600 प्रत्याशिनः निर्वाचनाय प्रयत्नशीलाः सन्ति। राज्ये सप्तमे अंतिमचरणाय च नैर्वाचनिक प्रचारः प्रचलति। सर्वाणि दलानि स्वस्वप्रत्याशिनां कृते नैर्वाचनिक प्रचारं कुर्वन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य विशाला जनसभाः सम्बोधयिष्यति। प्रधानमन्त्री सोनभद्र, गाजीपुर च जनसभाः करिष्यति इति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं मंगलं भूयात्।